ओम अक्षत प्रार्थना प्रिय भेदासोक्षता मच्छंत पुत्र कुतप्राण विष्णुवक्षत प्रार्थना शतमानं भवति शताय पुरुषश्शतेन्द्रिये आयुष्येवेन्द्रियवे प्रत्यतिष्ठतीम् ముందుగా వైష్ణవ దేవాలయాల్లో గణపతి ఆరాధన జరగదు, విశ్వక్సేన ఆరాధన జరుగుతుంది. ఈ విశ్వక్సేనుడు ఎవరంటే శ్రీ మహావిష్ణు సైన్యానికి సేనాధిపతి, అందుకే ముందుగా విశ్వక్సేన ఆరాధన జరుగుతుంది. ఓం విశ్వక్సేనాయ నమః. సూత్రదేనాతో సర్వదేవో నమస్కృత ఉపక్రాంతో మయా హాద్య వాసుదేవో మహోత్సవః నిర్విఘ్న సిద్ధయే తస్య వాసుదేవాఖ్యుజ్ఞానయ హిత్వా ओम ब्रह्म दिनां गुरु पूर्वा इदिरा गृहमे दिनां पांचरत्रान्तये तदेव लग्नं सुगन्ध देवातारा बलंचन्द्र बलंत देवा विद्या बलंदैव बलंत देवा लक्ष्मीपते तेंगं युगस्मनामि यत्र योगीश्वर कृष्णो यत्र पार्थो नाम पराभव येषाम् इन्दिवरश्यामो हृदयस्थो जनार्दनः आपदामापहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं यो नमः श्रीचण्डद्वारपालकेभ्यो नमः श्रीवैष्णवेभ्यो महाभागवतेभ्यो नमः नमस्कारं कुर्यात् ममोपत्तासमस्तवृतक्षेद्वारा श्रीपरमेश्वर गोत्रो भवायां विद्यासागर नामधेस्यां निर्मला नामधेस्यां साईकिरण नामधेस्यां सौम्या नामधेस्यां लक्ष्मी नरसय्या नामधेस्यां लक्ष्मी नामधेस्यां नरेश नामधेस्यां महेश गौड़ नामधेस्यां सात्विक गौड़ नामधेस्यां वर्षित गौड़ नामधेस्यां विश्वामित्र गोत्रो भवायां राजन्ना नामधेस्यां सायम्मा नामधेस्यां रविकुमार नामधेस्यां रजिता नामधेस्यां अंतेना सह कुटुंब ओम श्री आर्घ्यरूपिणे नमः आर्घ्यम ओम गंगायै पेत्रप्रयगर्भाद्यरूपिणे नमः पाद्यम ओम सरस्वत्यै अमृतरूपिणे नमः आचनीयात्मने नमः ओम वरुणायै ज्ञानीयात्मने नमः ओम शान्ताय शुद्धोदकरूपिणे नमः ओम संहं घंटाय नमः ओम जिंधामों घराय नमः ओम रं जगज्ज्योतिरूपाय नमः श्रीमा सूत्रवतीनाथ गजश्वमुखसेवितः प्रसन्नवशान्तः प्रभाकारः समप्रभः विद्रपाणि ऋषिकेशो विश्वारक्षपरायणः भक्तान्तराय विद्वान्ति आर्यामात्यकृपानिधिः विश्वक्सेनं चतुर्बाहं शङ्खं चक्रगदाधरम् आसनीतञ्जनीहस्तं विश्वक्सेनं तमाश्रये ओम शमुचे नान्यो वे बलो वदन्ति सा विश्वक्सेनानायन्ति ओभोद्भद्विष्णेति विश्वः सा विश्वक्सेनाविदाहवे तत्पुरुषाय विद्महे वेत्रहस्ताय धीमहि तन्नो शान्तः प्रचोदयात् ओम मोह विश्वक्सेनामावाहयामि ओम भुवः विश्वक्सेनामावाहयामि ओम स्वः विश्वक्सेनामावाहयामि ओम भोर्भुवः विश्वक्सेनामावाहयामि ओम आपोष्टमयो भवः तानावृच्चत्कदातनामहे चक्षसेयो विश्वतमोदकः तस्य भाजतनः उदतीर्वमादरः तस्मात् अरङ्गमावः यस्य क्षयाय जिह्वते आपो जनयन्तच्छनः श्रीमते विश्वक्सेनाय नमः शुद्धोदकस्नानं समर्पयामि अलगं मुखमे अक्षन्तलेशि नीजन्नि पस्मुखमेण शुद्धोदकस्नानं समर्पयामि सपरिवाराय श्रीमते विश्वक्सेनाय नमः
वस्त्रयुग्मं समर्पयामि सपरिवाराय श्रीमते विश्वक्सेनाय नमः पवित्रं समर्पयामि सपरिवाराय श्रीमते विश्वक्सेनाय नमः दिव्यश्री चन्दनं समर्पयामि विडिपुल् गंधद्वारां दुरादर्शां नित्यपुष्टाकलेशिनीं ईश्वरीं सर्वभूतानां स्वामिनोपप्लये श्रियं सपरिवाराय श्रीमते विश्वक्सेनाय नमः कुङ्कुमार्द्रद्रव्याणि समर्पयामि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् सपरिवाराय श्रीमते विश्वक्सेनाय नमः पुष्पैः पूजयामि नमः नमः नकोति अलगं पोकमीद अक्षंतल वेस्तु ओम श्रीमते नमः ओम सोत्रक्यसमेताय नमः ओम सेनेशाय नमः ओम सर्वपालकाय नमः ओम शोभनंघनाय नमः ओम मणिकुंडलंधराय नमः तप्तकांचनभूषणाय नमः करिवस्त्रकाय नमः हरिप्रियाय नमः सर्वश्वसत्वज्ञानाय नमः सर्ववेष्टफलप्रदाय नमः सपरिवाराय श्रीमते विश्वक्सेनाय नमः नानाविधमन्त्र पुष्पाणि समर्पयामि नमस्करोमि नमस्कारं చేసుకోండి అగరవత్తులు వెలిగి ఒకటి పండు తీసుకొని పండు నైవేద్యం పెట్టండి అగరవత్తులు వెలిగి పండు తీసుకో పండు మీకు లక్ష్మణ ఒకసారి దీపం చూపించు तद्विष्णोः परमं परगं सुधा पशन्ति सूरयः दिवीव चिक्षुराकृतं दीपपात्रपयामि दीपान्तरशुद्धा आचनीयं समर्पयामि मूर्धानं दिवो आरते पृथिव्यावाश समृत जातपट्नं कविगुं साम्राज्यवसन्नवसन्नपात्रं जनयन्त देवः ओम सपरिवाराय श्रीमते विश्वक्सेनाय नमः उदरापोषणं समर्पयामि हस्तप्रक्षालनं समर्पयामि पादप्रक्षालनं समर्पयामि ताम्बूलं समर्पयामि सुवर्णमन्त्रपुष्पाणि समर्पयामि मङ्गलनीराञ्जनदीपं सन्दर्शयामि दीपमाग्रापयामि दीपं सन्दर्शयामि नमस्करोमि नमस्कार गोविंद गोविंद सपरिवाराय श्रीमते विश्वक्सेनाय नमः आनाय ध्यानावाहन षोडोपचार पूजाय श्री विश्वक्सेन सुप्रसन्नो वरदो भवन्तो शुभकर्म विघ्नमस्तो गृहन्तः भवन्तः उत्तरे शुभकर्म विघ्नमस्तो ओम सपरिवाराय ते श्रीमते विश्वक्सेनाय नमः यदा स्थानं प्रतिष्ठयामि ओम यज्ञेन यज्ञमयजन्त देवः तानि धर्माणि प्रथमन्यासन्ति हनाकं महिमानश्चन्ते यत्र पूर्वे साध्या सन्ति देवः जय श्रीमन्नारायण अंदर आसमान ओम केशवाय स्वाहा ओम नारायणाय स्वाहा ओम माधवाय स्वाहा
तेन पवित्रेण शुद्धेन पूजते पापमानमरुतं तरेमां तिससे विष्णोः रदामसि विष्णोः पुष्टवामसि विष्णोः स्यूरसे विष्णोः त्रिवामसि वैष्णवामसि विष्णवे त्वा निम्बर्न कलशं నీళ్ళలో పసుపు కుంకుమ వేసుకోండి. ఓం గంధద్వారాంబురాదర్శామత్యపుష్ఠాకరిషిణీం ఈశ్వరీం సర్వభూతానాం త్వామి రూపత్వయే శ్రియం ఇది తీర్థంలో కొంచెం విశ్వసి. ओम धनुर्धरायाय विद्महे सर्वसिद्धि च धीमहि तन्नो धनः प्रचोदयात्. आववन्दन्तु दिवसे दीर्घायुः वदतु. आववन्दन्तु दिवसे दीर्घायुः वर्चसे स्तवृकीरिणो मन्यमानो मत्याञ्जो हवीमीं वदति. ओम युवा सुवासः परवितानयो भवन्ति ध्यायमानः मन्दिरेह नैवसुतियो मनसा देवायन्तः. ओम षण्णो देवी अभिष्टया आवो भवन्तु विदये शम्योरविस्रवन्तुनः. ओम धर्मनागा धर्मनाजिञ्जयेम धनतीव्रस्तनाधोपयेम धनुष्यत्रोरपकामं कृणोदो धर्मनाः सर्व प्रतिशोचयेम. ओम आकलशेषु धावदेव कलशम्. ओम आकल्पेश धावदेव विस्तृते परिष्ठते विष्टे यज्ञेषु वर्तते. ओम षण्णो देवी विष्टया आपो भवन्तु पतये शम्यो रविस्रवन्तुनः. आपो वा इदं सर्वा विश्वा भूतान्यापाः प्राणवः प्राणावः आपः पशवो आपन्नमापानमापसंग्राणापो विराडापो ज्योतिर्विश्वाप सत्यामाप सर्वदेवता आपो भूर्भुवस्वरो. ओम प्रभो यज्ञेषु देवायन्तो अर्चन्त्यावनमो महे पृथिवे ईशाध्ये येषं ब्रह्मण्यसामानि विप्रा विश्वेन्तो वनेन शाकः. ईशाध्ये येषं ब्रह्मण्यसामानि विप्राय वनेन शाकः. ओम यः परिणीर्य आपला पुष्पयाश्च पुष्पिनी बृहस्पति स्थानो मुञ्चत्वगुंहसः. गोविंद गोविंद यह परिणीर्य आवला पुष्पयाश्च पुष्पिनी बृहस्पति स्थान मुञ्चत्वगुंहसः. చేతులక్షంతో తీసుకోండి. నీ మనసులో నమః. ఓం పరమధామస్థిత కామ్యాయుద్ధావతార ఇహ విమంత్రసిద్ధిధ మంత్రశిరోభా నమో నమః. ఓం సహస్రముపత్ భగవాన్ సుదర్శన ఆగర్షకశ్చాయ స్వాహా. సపరివారాయ శ్రీమతే సుదర్శనాయ నమః. ఓం మహాసింహాయ
महावीराय नमः ओम दिव्यसिंहाय नमः ओम महावीराय नमः ओम उग्रसिंहाय नमः ओम महादेवाय नमः ओम स्तंभजाय नमः ओम उग्रलोचाय नमः ओम रौद्राय नमः ओम सर्वभूतकर्ताय नमः श्रीमते नमः योगानंदाय नमः मरये नमः कोलाहलाय नमः चक्रे नमः विजयने नमः जयवर्धनाय नमः पंचनाय नमः परब्रह्माय नमः मघोराय नमः घोरविक्रमाय नमः ज्वलन्मुखाय नमः महाज्वालाय नमः अम्बलाक्षाय नमः सहस्राक्षाय नमः धूम्ररिक्षाय नमः लक्ष्मीनारसिंहाय नमः उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्योर्नमाम्यहम् ओम सपरिवाराय श्रीमते सुदर्शनाय नमः आद्यं परिकल्पयामि आदेहोपाद्यं समर्पयामि मुख्य आचमनीयं समर्पयामि ओम आपो इष्टमयोर्वः ताना उच्चत्तदातना महेरणा चक्षसे योगश्वतमोरतः तस्य भारतनः औषधिर्वमादरः तस्मात् अरङ्गमावः यस्य क्षयाय जन्मते आपो जनयन्तक्षणः शुद्धोदकस्नानं समर्पयामि गन्ध्योस्परिकुङ्कुमां समर्पयामि वस्त्रयुग्मं समर्पयामि अक्षतापरिवेशस्य गणपति गोविन्द युवं वस्त्राणि शिवसावसते युवारचन्द्रो मतोः सर्गः अवतीरता मार्गानि विश्वावरुणो सचेते वस्त्रयुग्मं समर्पयामि पुष्पमालां समर्पयामि पुष्पैः पूजयामि ओम मानव युगं जातवेदं दीपान्तरशुद्ध आचरणीयं समर्पयामि ओम ओम लक्ष्मी जगदाधाक्षे सेवसरक्षते क्षेमान्तराय सर्वेशाय श्रीगणेशामङ्गलम् अस्तु शिरसवस्तुति वासना वास्तोरसे श्रीरसविनाथाय देवाराधाय मङ्गलम् गोविन्द गोविन्द చేతిలో మనందరం రక్షణతో తీసుకోండి ओम आनाय ध्यानावाहन षोडोपचार पूजाय श्री सुदर्शनः सुकृतः सुप्रसन्नो वरदः भवन्तो कुम्भस्य चतुर्दशतेतो मूर्तिपाणिन्यस्य तेषामस्तेषु प्राकारिक्रमेण ओम आपः शिव आपसन्तो ओम गन्धः सुगन्धः पान्तो ओम अक्षतः स्वस्ति अक्षन्तः पान्तो ओम पुष्पिनः पान् सौमनस्यमस्तो ओम दक्षिणः पान्तो ऐश्वर्यमस्तो ओम गर्भाः पान्तो पवित्रमस्तो ओम केशामङ्गेषु दर्भन्त्यात्वा ओम स्वामिनः मनसा मदीयदा समाहितमनसास्मः यत् प्रतिवचनं प्रसन्नन्तु भवान्तः प्रसन्नास्मः यत् प्रतिवचनं भवान्तिरानुज्ञातः पुण्यः वाच्यैष्ये वाच्यता ओम भगवद्बलेन भगवद्वीर्येण भगवत्यसः भगवतः कर्मण करिष्यामि भगवानेव स्मरीय प्रवृत्तिः सर्वशेषः आत्म्यानयनां सदानां ओम भगवान् पवित्रम् ओम वासुदेवः पवित्रम् ओम तत्पादो पवित्रम् ओम तत्पादोदकं पवित्रम् ओम तस्तात् पुण्याः भवन्तो भ्रुवन्तो पुण्याः मस्तो ओम भोर्भुस्वः सर्वतलरेण्यं भगवोदिवस्य धीमहि धियो यो नः प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ओम एकपदे द्विपदे त्रिपदे सहपद्यसे नमस्ते तुलोय दर्शिताय पदाय परोसे सावधौमो प्रपादो एषा सफलप्रकृतिः एषा तत्परं ब्रह्म एषा तत्परमात्मा ओम चित्तरव सर्वैक सर्वेश्वर सर्वदर्शी सर्वद्वेषात्मा समाधारयन् अन्यो नाजनान्तः वेता दुरित भयक्रोधः निर्दोषः निर्वोधिष्ठ भगवान् दीर्घायुरस्तो
दीर्घायुष्यां भगवान् वासुदेवः करोति शिवं पानीयमस्तु शिवं पानीयां भगवान् वासुदेवः करोति अक्षते रक्षतं चास्तु अक्षतामलोघां कुशलं भगवान् वासुदेवः करोति सुमानसः सौनस्यमस्तु सौनस्यं भगवान् वासुदेवः करोति भगवान् वासुदेवो वर्धते ओम भगवान् संकर्षणो वर्धते ओम भगवान् प्रद्युम्नो वर्धते ओम भगवान् युद्धो वर्धते ओम भगवान् पुरुषो वर्धते ओम भगवान् सत्यो वर्धते ओम भगवान् अच्युतो वर्धते ओम भगवान् अनन्तो वर्धते ओम भगवान् वासुदेवः प्रीयते ओम भगवान् संकर्षणः प्रीयते ओम भगवान् प्रद्युम्नः प्रीयते ओम भगवान् युद्धः प्रीयते ओम भगवान् पुरुषः प्रीयते ओम भगवान् सत्यः प्रीयते ओम भगवान् अच्युतः प्रीयते ओम भगवान् अनन्तः प्रीयते ओम भगवान् वासुदेवः शान्तिरस्तु ओम भगवान् संकर्षणः शान्तिरस्तु ओम भगवान् प्रद्युम्नः शान्तिरस्तु ओम भगवान् युद्धः शान्तिरस्तु ओम भगवान् पुरुषः शान्तिरस्तु ओम भगवान् सत्यः शान्तिरस्तु ओम भगवान् अच्युतः शान्तिरस्तु ओम भगवान् अनन्तः शान्तिरस्तु ओम शुद्धयस्तु परमदेवो वासुदेवास्तु शुद्धये संकर्षणा शुद्धये चास्तु प्रद्युम्ना च शुद्धये अनिरुद्धः केशवस्य श्रीमन्नारायणसदा माधवा शुद्धये चास्तु नरसिंहास्तु शुद्धये अमृतहरिणश्चापि श्रीवच्चास्तु कांतात्मराजश्चास्तु कारणेमास्तु शुद्धये पारिजातहराचास्तु लोकनाथः शुद्धये दत्तात्रेयश्च भगवते शुद्धे सदा कलिक सर्वदोषायाङ्कारः शुद्धे सदा देवः पादशनप्रभुः शुद्धये सन्ति सर्वेषां धना वैष्णवानां तपस्विनाम् ओम समाहितमाचास्तु पुण्याः सर्वशक्तुः शङ्ख चक्र गदा पद्म सर्वेश्वरः प्रियन्तां वासुदेवयः श्रीपति सर्वसिद्धः प्रियन्तां मध्य पूर्वोक्तकसे देवतः ओम यत् पुण्यं नक्षत्रपुष्यं यादवैसु नक्षत्रं नैति यावत् तत्र सूर्य गच्छते यत्र जगन्यं पश्यात् दावितः करुते इत्यादि स्यात् ओम पुण्याः एवं कुर्यात् स्वस्ति नो इन्द्रो वृद्धस्य वा स्वस्ति नो पूषस्य वेदाः स्वस्ति नो तारक्षो अधिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु बुद्ध्यात्महवे नामत्वो ज्ञात्यो मित्रो देवो मित्रो देयन्नो हस्तो अनोराधन हवीतवत्रेण तत्तं देवेव शरभास्तवीरः हिरण्यवर्षे पावकयास्यातः कश्यपो यस्मिन्द्रः अग्निया गर्भं ददिरे विरूपस्थान आवश्यकं स्योना भवतो यासार्भं राजा वरुणो याते मन्त्रे सत्यामतो कृष्णाञ्चरण मजुष्टदशे पावकस्थान आवश्यकं स्योना भवतो यासा आं देवा दिवि त्रोतिवक्षं या अन्तरिक्षे बहुधा भवन्ति यः पृथिवीं वयसदन्ति शुक्रदृष्टे देवमुनविः आग्ने दक्षिणे पुनः हिमा येन देव आपुनातो येन आपो दिव्याक्षः येन दिव्यब्रह्मणा इदं ब्रह्म पुनीमहे यः सत्कृपायास्तकृपाणि भूतीन्द्रभूतये श्वासितशरण्यभावद्धीतिभूत लक्ष्मीनरसिंहस्याः मम देहि कलावलम्बम् बंधन చేతులక్షంతో తీసుకుంటాం ఓం సుదర్శనాయ విద్మహే మహాజ్వాలాయ ధీమహి తన్నో చక్రః ప్రచోదయాత్ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजा चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां मावाह जातवेदो लक्ष्मीमनपगामिनीं प्रभासा यशसा ज्वलन्तीं श्रियं लोके देवा जुष्टां कारान्तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्वेणश्यतां त्वां मृणे आदित्यवर्णो तपसो विजातो वनस्पतिस्तवृक्षोदबिल्वः तस्य बलान् तपसार्धन्तो मायान्तरायाश्च बाह्य लक्ष्मीं उपैतुमां देवसगाः कीर्तिश्रमैनासः प्रादुर्भूतोऽसुराराश्रयस्मिन् कीर्तमृद्धं तदातवे शुक्पिपासां मलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम्
अबोधिर्मासवृद्धिञ्च सर्वाणि दृढमे गृहात् गन्धद्वारां द्वादशां नित्यपुष्टाङ्करेषणीं ईश्वरीं सर्वभूतानां त्वामि होपव्यये श्रियम् गन्धद्वारां द्वादशां नित्यपुष्टाङ्करेषणीं ईश्वरीं सर्वभूतानां त्वामि होपव्यये श्रियम् मनसः काममाकृतिं वादसत्यवशीमहे पशूनागं लोभमन्यस्य महेश्वरी श्वेतांशः कर्दमेनां तथा भूत्वा मयि सम्भवकर्तमा श्रियं वासयामि कुले मातरं पद्ममालिनीम् आपसृजन्त सिद्धानि चिक्लेतवसमे गृहे आर्द्रां पुष्करणीं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं ध्यातवेदो ममावः आर्द्रां यक्करणीं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं ध्यातवेदो ममावः तां मावाह जातवेदो लक्ष्मीमर्वगामिनीं यस्यां हिरण्यं विन्देयं प्रबोधोगा बोधविन्देयं पुरुषानहं पद्मप्रिये पद्मिनी पद्महस्ते पद्मालये पद्मतराकाक्षे विष्णुप्रिये विष्णुमनोनकोले त्वां भातमयि सन्निधस्य नो लक्ष्मीः प्रचोदयात् अत्वं सहारतीयः ओम कल्याणपदगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय मङ्गलम् ओम नमो भगवते अनन्तसहस्रशीर्षधर्मक्षीरमृतवर्णशायिने शेषो भोगपराङ्कराय गरुडवाहनाय वासुदेवाय नमः पितवा संकर्षणा प्रद्युम्ना ऐवद्दाहया शीर्षा भाराः नरसिंह वामन त्रिविक्रमरामकृष्णवरप्रद नमो अस्तुते असुरदित्ययक्षराक्षस भूतपिशाच सिद्धयोगिनि ढाकिनि ब्रह्मराक्षस विनायक पूतरेव स्कन्द पुरोगामग्रह नक्षत्रग्रह अन्यञ्च महग्रह अनहनदः दः पच पच मत मत शप शप पादया पादय अख्यात अख्यात गृहाणा नवेश ध्वंसया ध्वंसया त्रासया प्रार्थया द्रोह्या द्रोह्या चित्रेण गदाय वज्रेण अस्मिन् कुरु सहस्रार सर्वमुख्य प्रहरणायुधा बाहु जय जय विजय अनंत पराजित अप्रतिहत सहस्रनेत्र प्रज्वला प्रज्वला ज्वाला ज्वाला विश्वरूप मससोदर महापुरुष वैकुंठ नारायण पद्मनाभ ऋषिकेश सर्वभूतवशीकरण शंख चक्र गदाधर सर्वनागप्रदान सर्वदेव महेश्वर सर्वग्रह निवारण सर्वयज्ञ प्रवक्नन सर्वदुःख प्रशमान सर्वज्वर विनाशन सर्वबुद्धमोशन सर्वस्वप्नुनाशन सर्वभूत नमस्कृत सर्वभूत दर्शन जनार्दन नमो अस्तुते नमस्कार अयं मुहूर्तो हस्तो विश्वेतते सवानेषु जगाधामागवासुमदे यत्पुरुषं समोपावृणेश्वरभया ऋषिबन्धवे बृहस्पतिनक्षत्रप्रभुद्वा दुष्टभोजोषुवितं मुग्रवीरमिन्द्रस्तोमेन पञ्चदशेन मध्यमिदं वादेन सागरेण रक्षाम् गोविंद शरभया ऋषि बंधवे बृहस्पतिनक्षत्रप्रभुद्वा दुष्टबोध्योषुविदं मुग्रवीरम् इन्द्रस्तोमेन पञ्चदशेन मध्यमिदं भावेन सागरेण रक्षाम् सर्वकल्याण सर्वशत्रु निवारणं आयुर्वृद्धिकरण पुत्र श्रीकीर्तिवर्धन मृदिकेवस्य देवस्य वन्द्यत् कर्मा कौतका ओम त्रमिन्द्रो वितरमिन्द्रं हवे हवे स्वाहावंशमिन्द्रं हवे शुक्लपुरोहोतमिन्द्रं स्वस्तिनो भागवद्वत्विन्द्रः ओम विश्वेते सवानिजगार्धामागवासुमते यत्पुरुषमृतमसवोपावृणेश्वरभय ऋषिबन्धवे बृहस्पतिनक्षत्रप्रभुद्वा दुष्टभोजोषुविदं मुग्रवीरमिन्द्रस्तोमेन जंगल తీసుకోండి
ఏం చేద్దాము ఒక పువ్వు తీసుకొని నీళ్ళు ముంచి దానికి పసుపు కుంకుమ అక్కడ పెట్టి यज्ञो भवेत कुंकुम चंद्र पुष्प अलंकारं कृत्वा विष्णोः वडामसि विष्णोः पुष्पवामसि विष्णोः स्योरसि विष्णोः द्रुवामसि वैष्णवामसि विष्णवे त्वां अक्कं चरवतु दिब्बल्लो आति पंडतन मानो एवं से जातवे रोगामश्वं पुरुषं जगतो अभिप्रदग्न आगहि श्रिया मा परिपालया मंगलते विष्णोः वडामसि विष्णोः पुष्पवामसि विष्णोः स्योरसि विष्णोः द्रुवामसि वैष्णवामसि विष्णवे त्वां यज्ञो भवेत देवताभ्यो नमः षोडोपचार पूजाय विष्णोः वडामसि विष्णुं पवित्रं प्रजापतिताजं स्वस्तं आयुष्यमग्रं प्रजमस्तम् यज्ञो भवेतं धर्मस्वतेजः अयं देवाय पुनरागमनीयं यत्वा तनान्तरं कन्या गृह्त्वा ओम विष्णोदकं वीर्याणे प्रबोधः पाद्यवायो वामेर झागुंसियो अस्कभयतरं सदस्तं चक्रमानसे धरगयो विष्णोः वडामसि विष्णोः पुष्पवामसि विष्णो विश्वांबरशरमणः न पुत्रीं विश्वांबरशर्म యొక్క మునిమనవాల చతుర్వేదాశాఖాధ్యాయనే రత్నాకర శర్మణः పౌత్రీం रत्नाकर शर्मा యొక్క మనవరాలు చతుర్విధా శాఖాధ్యాయిని క్షీరానవ శర్మణః పుత్రీ క్షీరానవ యొక్క కూతురు సలక్ష్మీ చతుర్విధా శాఖాధ్యాయిని సలక్ష్మీ యశస్కారం బలవంతం ప్రభుత్వం రాజాపతి భవాభవ సంకీర్ణ నాగశ్వం పతర్నా సమంగళ్య సతతాం దీర్ఘమాయుః ఇత్పారపక్షోళయామి यज्ञायां घातं यज्ञपतये दैवेः स्वस्तिरस्वनः स्वस्तिर्मानुषेभ्यः ओर्ध्वञ्चिकादवेशचं षण्णो हस्तद्विपदेः शञ्चतुष्पते ॐ शान्ति शान्ति शान्तिः सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपादो स भूमिं विश्वतोर्त्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष ये वेदगुं सर्वं यद्भूतं यच्छवव्यम् उदामृतप्रस्येषानः यधन्नेनातिरोहति एतावानस्य महिमाम् अतोऽध्यायां विश्वपुरुषः पादोऽस्या विश्वाभूतानि त्रिपादस्यां मृगन्ते त्रिपादोद्भोमुदय पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं याक्रामतो शासनाशने अभि तस्मात् विराजदायता विराजो अधिपुरुषः सजातो अत्यर्चता पश्चाद्भो मतो मुरः यत् पुरुषेण अविशाः देवा यज्ञामतन्वता वसन्तो अस्य ध्रुवमेते तत्पुरुषस्य विश्वमाधानं प्रेम वेदाः वेदं पुरुषं महान्तम् आदित्यवरं तमतः परस्तात् तमेवं विद्वानमृतः भवति ज्ञान्यभ्यन्ता विद्यते जनायां प्रजापतिश्चेरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरः परजानन्ति योनि मरीचीनां कथमिच्छन्ति वेदतः यो देवेभ्यो आतपतिं यो देवोनां पुरोहितः पूर्वो यो देवेभ्योज्जातः नमो वृक्षाय ब्राह्मये वृक्षं ब्राह्मं जनयत देवः हरिः ओम तच्छन्योरावणि लक्ष्मी नरसिंह ओमक्षर प्राक्षताम्य वेदासवक्षतामच्छन्द पुत्रकतपरां कृष्णलक्षता राक्षतां संघटिताम्रि कमलामलका తోనిస్తాం వివాహ సమయంలో స్వామి అలసిపోతాడు అలసిపోయినప్పుడు ఈ మధుపరకం అనేది మనం ఇస్తాం దదిక్రావన్నో అకారిషం జిష్ణోవచః సురభిలిముఖకర ప్రాణ ఆయగం తార్షత్ ఓం మధుపరకో మధుపరకః
ధనిక్రాభన్నో అకార్షం జిష్ణోరశ్వస్య వజ్రః సరభినో ముఖకరో ప్రాణకం ఆయకం తాజ్ ఓం మధుపలకః ధనిక్రాభన్నో అకార్షం జిష్ణోరశ్వస్య వజ్రః సురభినో ముఖకర ప్రాణో ఆయకం తాజ్ ఓం మధుపలకః ఓం యం మధులోమధాభ్యం పరమమణ్హాద్యం వీర్యం తేనాహం మధులోమధవ్యేన పరమేణ నాధ్యేన వీర్యేణ పరమోన్నదో మధవ్యసాని చూపి सर्गः अवतीर्णकामार्तानि विश्वावरुणो सचेते वस्त्रध्वं समर्पयामि चरणं पवित्रं प्राण शुद्धोदकवर्णैः परिवृते जम्बो कक्षकुशक्रौञ्च शलमपुष्कराख्या सप्तद्वीपैरावृते अमरावती यशो प्रकृते पुण्यपत्तनैः प्रकाशिते इंद्र अग्नियम नैऋति वरुण वायुकुबेर ईशान्यष्टदिक्पालैः पालिते लोका कलिंग काश्मीर काम्भोज सौरीर सौराष्ट्र महाराष्ट्र मागध मालव नेपाल केरल चौलंडा पुलेन्द्र आंध्र हुनो दशनगौर भोज कुक्कुम गंधर विदाह विदेह बहुलिका बर्बरा केकया कोसला कुंतलग्रह यमुना सरस्वती कृष्णवेणी बाहुदा भीमरते तुंगभद्रा रेणुका मालापहारिणी कावेरी कुतमला ताम्रवर्णी विशाखा कौशिकी गंडकी विचित्रका वशिष्ठ प्रवरा काश्यपी सरयू सर्वपापाः पुष्पवती हरवणकरतोया उदरा भार्या काशी कांची अवंतिका पुरी धारावती प्रभुते पुण्यपत्तनैः विराजते इंद्रकशिरोक्ताम्रगभस्तनायक सौम्य गंधर्वचार भरतांचरादर्शय दिष्टिते श्री वेंकटाचलादि पुण्यक्षेत्रे गंगा गौतमी सरयो नर्मदादि पुण्यनदी विराजते सौ भूमध्यरेखः पूर्वदिग्भागे भूप्रवष्टोपरिमितस्य द्विशतसहस्रयोजन अमृत विस्तार श्रीमद् नारायण इस्यनाभि सरोज विद्यमानस्य सहजतोत्पत्तेतोः परब्रह्मणः युक्तस्य ब्रह्मणस्य प्रत्युत्तरः विशिष्टांच नव्यब्रह्मणः तेषां मध्यकरणब्रह्मणः फलमायुर्वशतं तदायते प्रथम वर्षे प्रथम मासे प्रथम पक्षे प्रथम दिवसे व्यूहान तृतीय मुहूर्ते त्रयोदशिकान्ते कृतः दक्ष भौम्य रौद्र धर्म रौच भौम्य चतुर्दश मन्वन्तरेषु मध्यक सप्तमे द्वैवतस मन्वन्तरेषु मस्य कूर्म वराह नरसिंह वामन वा ఒక ప్లేట్ ఇవ్వండి मम अनादि अविद्या वासनया प्रवर्तमाने अस्मिन् संसार चक्रे महति नाना योनिषु जनित्वा केनापि भाग्य विशेषेण इदानीं मम मनुष्य जन्म प्राप्तवतः मम जन्म प्रभृति एतत् क्षणपर्यन्तं कृतानां नवविधानां महा पातकादि उपपातकादीनां सद्यः श्रीमन्नारायण रूप कैंकर्य रूपं कन्यादानं अहं करिष्ये इति संकल्पया हिरण्यगर्भसमवर्तत्रागे भूतस्य राजपतिरेखा असित् सखा गारपति विन्द्यमुदेवं कस्मै देवाय हविषविधेमः ओम नमः पुंडरीकाक्ष नारायण जगन्माय अभिराम शरीरेषु पीताम्बर समुज्ज्वला क्षीरासागर संभोता पारिजातादि सोदरीं सर्वलक्षण संपन्ना सर्वभरण भूषिता महालक्ष्मी वा कन्या तुभ्या भास्या विष्णवे गृहाणा जगत योगक्षेमाय पुरुषोत्तमा అమ్మవారి చేతులు మీ చేతులు ఉన్నట్టు స్వామికి అప్పయ్యపినట్టు ఈ మంత్రంతో చేసి ఒక్కొక్క పండుగ తీసుకోండి
चतुर्दश यस्य तस्यः प्रधानेन अतः शान्तिं प्रयश्च मे ఇది మనం ఏం చేసినాము గోవును దానం చేసినట్టు ఈ మంత్రం నెక్స్ట్ దానం ఒక పండు తీసుకోండి सर्व सत्य श्रेया भूमि वराहेन समुद्रता यस्य तस्यः प्रधानेन अतः शान्तिं प्रयश्च मे నెక్స్ట్ దానం హిరణ్య దానం అంటే బంగారం దానం చేస్తాం ఇంకో పండు అండ్ హిరణ్య గర్భస్థం హేమాబీజం విభావాసహో అనంత పుణ్య ఫలాదాం అత శాంతిం ప్రయశ్చ మే నెక్స్ట్ దానం సాలగ్రామం సాలగ్రామం అంటే నారాయణ सालग्राम शिलाचक्रे भुवनानि चतुर्दश यस्य तस्यः प्रधानेन आदिशान्ति प्रयश्च मे మనం ఎన్ని దానాలు చేసినాం ఇప్పుడు 5 దానాలు చేసినాం మొదటిది కన్యాదానం చేసినాం రెండో దానం ఏం చేసినాం భూదానం ఎందుకంటే వాళ్ళకు కూతురు ఉన్నట్ల పాలు అవసరం ప్రతిరోజు గోదానం చేసింది తర్వాత భూదానం అంటే ఆయన స్వామికి ఇల్లు ఉందో లేదో అని చెప్పి భూదానం కూడా చేసి ఇల్లు కట్టుకోవాలి నిర్మించుకోవాలి తర్వాత హిరణ్యదానం అంటే బంగారం తర్వాత ఆ ఇంట్లో దేవుని పెట్టి పూజించుకున్నందుకు సాలగ్రామం మొత్తం 5 దానాలు ప్రతి బాబు 5 దానాలు అందరు చేసిన había dos películas ahí. Había परिरंभो गुणानानिधिः पूर्वाचार्यकरंभसे वितपदः श्रीपाञ्चरात्रः नमः विश्वक्सेन विभीषण प्रदभिः भक्तैः सदा सेवितः भायानो भगवत् पुराणपुरुषः कुर्यात् सदा मङ्गलम् सावधान सुमुहूर्ते सावधान सुलग्ने सावधान श्रीलक्ष्मी कमलालया वसुवती रामानुजधाक्षणी कल्याणी सकलेश्वरी सरसिजा भाग्यानुसंधायिनी शोभांगी विमलेश्वरी विमलिनी नारायण श्री सती आयान भगवान पुराण पुरुषः कुर्यात् सदा मंगलम् सावधान सुमुहूर्ते सावधान सुलग्ने सावधान श्रीरंगा गरुडाचलाग्निगिरि सिंहाचल मंदिरे वैकुंठे कनकाचले यादगिरि नारायण केचले लोकलोका महाचले शतो पुण्याचले श्वाश्रियाः पायान भगवान् पुराण
मुहूर्ते सावधान सुलग्ने सावधान। श्रीरामपत्नी जनकविष्णुपत्नी भुवनैकमाता वधूवराभ्यां वरदा भवन्तु। शुभलग्नः सावधान सुमुहूर्ते सावधान। श्रीरामानुज भटारिणगोपन संकर्षण श्री सदर्शन पांचजन्या भरते चार्ये सदा वैष्णवे एतत्ते भागवतोत्थमे संयुक्तः श्रियाः पायानो भगवान् पुराणपुरुषः कुर्यात् सदा मङ्गलम्। सावधान सुमुहूर्ते सावधान सुलग्ने सावधान। अयं मुहूर्तः मुहूर्तोऽस्तु। देव विद्याबलं दैवबलं लक्ष्मीपते तेन्द्रं युगं स्मरामि। शुभलग्नः सावधान सुमुहूर्ते सावधान सुलग्ने सावधान। దేవుడి మీద కాకుండా షడగోపం మీద అక్షంతలు వేసి అందరూ నమస్కారం చేసుకోండి. షడగోపం అయం ముహూర్తం दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षजाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्ण परमात्मने नमः। ओम प्रकृत्याय नमः विकृत्याय नमः विद्याय नमः सर्वभूतहितप्रदाय नमः श्रद्धाय नमः विभुत्ये नमः सुलभ्ये नमः परमात्मिकाय नमः वाचे नमः पद्मलयाय नमः पद्माय नमः सुछये नमः स्वाहाय नमः सुधाय नमः धान्याय नमः हिरण्मये नमः नित्यपुष्टाय नमः विभवर्यै नमः आदित्याय नमः दित्ये नमः दीप्ताय नमः वसुन्धराय नमः वसुधारिण्यै नमः कमलाय नमः कान्ताय नमः क्षामाय नमः संभवाय नमः अनुग्रहपदाय नमः बुद्धये नमः अनघाय नमः हरिवल्लभाय नमः अशोकाय नमः अमृताय नमः दीप्ताय नमः लोकशोक विनाशिन्ये नमः धर्मनिलयाय नमः करुणाय नमः लोकमात्रे नमः पद्मप्रियाय नमः पद्मस्ते नमः पद्मक्षे नमः पद्मसुन्दरिजे नमः पद्मोद्भवाय नमः पद्ममुख्ये नमः पद्मनाभप्रियाय नमः रमाय नमः पद्ममालाधराय नमः देव्ये नमः पद्मिन्ये नमः पद्मगन्धिन्ये नमः पुण्यगन्धाय नमः सुप्रसन्नाय नमः प्रसामुख्ये नमः इंदिराय नमः इंदुशीतलाय नमः आह्लादिन्ये नमः पुष्टे नमः विश्वजन्ये नमः तुष्टे नमः दारिद्र्ययुद्धमुसन्ये नमः देव्ये नमः सर्वद्रुपवारिण्ये नमः नवदुर्गाय नमः महाकाल्ये नमः ब्रह्मा विष्णु शिवात्मिकाय नमः त्रिकालाग्नसम्पन्नाय नमः भुवनेश्वर्यै नमः लक्ष्मी नमः गोदेव्ये नमः भूदेव्ये మీ భర్తలకు వచ్చేసింది. అందరూ ఒకసారి నమస్కారం చేసుకోండి. గోవింద గోవింద మాంగళ్యం తంతు నానేనా లోకరక్షక పాహి మాం సపట్టుకోండి. గాంధీ వశరధా
శుభప్రదం అయం అయం ముహూర్తో సుముహూర్తో అస్తు. అందరూ దగ్గరికి వచ్చి అక్షంత శిలభూమి మీద నమస్కారం చేసుకొని వెళ్ళండి. ఒక్కొక్కరు శటభూమి మీద శిలభూమి